गङ्गम् हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणम् समालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदातु मम मङ्गलदेवताया मुग्धा मुहुम् विदधति वदने मुरारे प्रेमस्रवा प्रणिहितानि गदागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियम् दिशतु सागरसम्भवाय आमीनाक्षमधिगम्य मुदा मुकुन्दम् आनन्दगन्धमणिमेघमनङ्गतन्त्रम् आकेकरस्थितकनी निकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गजयाङ्गनाय बाहुन्तरे मधुजितच्युतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतो विकटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदानि दधितो रसिकैटभारे धाराधरे पुरतिया कडिदङ्कनेव मातुः समस्त जगदाम् महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तम् पदम् प्रथमः खलु यत्प्रभावात् माङ्गल्यभागि मधुमाधिनि मन्मथेन मय्यापदेस्तदिह मङ्करमीक्षणार्थम् मङ्गालतम् च मकरालयकल्यताय विश्वामरेन्द्रपद विभ्रमदानदक्षम् आनन्दकेतुरधिकम् मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणवीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिराय इष्टाविशिष्टमतयोऽपि यया दयाद दृष्ट्या त्रिविष्टपदम् सुलभम् लभन्ते दृष्टिप्रकृष्टकमलोदर दीप्तिरिष्टा पुष्टिम् कृषीष्ट मम पुष्करविष्टराय
पवनो द्रविणाम्बुधारा अस्मिन् न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः गीते वदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताया तस्यै नमः त्रिभुवनैक गुरो तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभक्तनिकेतनायै तुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु लालीगरिमालनायै नमोऽस्तु दुर्गोरभिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्दायुधवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोऽस्तु विष्णोरुरचित्रितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिविरक्षितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यदानि मामेव मादरनिशम् कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पद सन्तनोति वचनाङ्गमानसै मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमा
हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिग्गत्तिदिक्कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगदाम् जननीमहेश लोकाधिनाथ गृहिणी अमृताब्धिपुत्री। कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरुपाङ्गैः अवलोकय मामकिञ्चनानाम् प्रथमम् पात्रम् कृत्रिमम् जयाय। सुवन्तिये स्तुतिभिरवीभिरन्वनम् त्रयीमयी त्रिभुवनमातरम् रमा गुणाधिका गुरुतर भाग्यभागिन भवन्ति ते भुवि बुधभाविताचर्या भवन्ति ते भुवि बुधभाविताचर्या।